ఓం నం నమో భగవతే రుద్రాయ. ఓం నమస్తే రుద్రమన్యవౌతోతైషవే నమః. నమస్తే అస్తు ధన్వనే బాహుభ్యాముతతే నమః. యాతైషు శివతమా శివం బభూవతే ధనుః శివాసరవ్యాయా తవ తయా నో రుద్రమిడయా. యాతే రుద్రశివా తనోరఘోరా పాపకాశిని తయా నస్తనువాశం తమయా గిరిశంతాభిచాకషీ. యామి శృంగిరి సంతహస్తే బిభర్షస్తవే శివాంగిరిత్రతాంకురమాహి గుంసేః పురశం జగత. శివేన వచసా త్వా గిరిశాచ్ఛావదామసి యథా నః సర్వమిద్విష్వగ్గుం సుమనా అసత. అధ్యవోచతి వక్తా ప్రథమో దేవ్యాభిషక అహేగుశ్చ సర్వాన్ జంభయన్ సర్వాశ్చ యాతు ధాన్యః. అసౌ యస్తామ్రో అరుణౌ బభ్రుస్వ మంగళః. ये चैवागुं रुद्रा अभितो दिक्षश्रुता सहस्रशो वैशाखं हेडयीमहे. अशो यो वसर्पतनीलग्रीवो विलोहितः उतैनं गोपा अदृसन्नदृसन्नुदुहार्यः. उदयनं विश्वाभूतानि सदृष्टो मृडयातिनः. नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे. अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः. प्रमुञ्च धन्मस्तमभयोरात्म्योर्जाम् याश्च ते हस्तैः सवपराता भगवो वप. अवतत्तनुस्तवगुं सहस्राश्वधे श्वधे निषेर्य सल्यानामुखः शिवो नः सुमना भव. विज्जन्धनः कपर्दिनो विशल्यो वाडवागुम्मुता अनेसन्नस्य सुरापुरस्य न सङ्गतिः. याते हेतुर्मेढुस्तमहस्ते बभूवते धनुः अस्मान् विश्वतस्तमयक्ष्मया परिभुजा. नमस्ते अस्त्वायुधायानातताय धिष्णवे. उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः. अथो येषु धिस्तवारे अस्मिन्नदेहितं श्रीशम्भवे नमः. नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. नमो हिरण्यवाहवेशेनान्ये दिशां च पतये नमो नमः. वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः. सस्पिञ्जराय त्वसेमते पथीनां पतये नमो नमो. बुभ्लुषाय विव्याधिनेनानां पतये नमो नमो. हरिकेशायोपवेदिने पुष्टानां पतये नमो नमो. भवस्य हेत्यै जगतां पतये नमो नमो. रुद्राय तदाविने क्षेत्राणां पतये नमो नमः. सूताय हन्त्याय वनानां पतये नमो नमो. रोहिताय स्थपतये वृक्षाणां पतये नमो नमो. मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो. भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः. उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः. कृष्णवीताय धावते सत्त्वानां पतये नमः. नमः सहमानाय निव्याधिन आभ्याधिनीनां पतये नमो नमः. ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो. निषङ्गिणे सुधमते तस्कराणां पतये नमो नमः. वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो. निचेरवे परिचरायारण्यानां पतये नमो नमः. स्त्रिकाविभ्यो जिगागुंसद्भ्यो मुष्णतां पतये नमो नमो. सिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमो. शिणे शिणे गिरिचराय कुलुञ्चानां पतये नमो नमः. सुमद्भ्यो धन्माविभ्यश्च वो नमो नमः. आतामानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः. आयच्छद्भ्यो विसृद्भ्यश्च वो नमो नमः. सद्भ्यो विद्यद्भ्यश्च वो नमो नमः. आसीनेभ्यः शयानेभ्यश्च वो नमो नमः. सुपद्भ्यो जागृद्भ्यश्च वो नमो नमस्ते. तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः. सभाभ्यः सभापतिभ्यश्च वो नमो नमः. अश्वेभ्यो स्वपतिभ्यश्च वो नमः नमः. व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः. उगणाभ्यस्त्रिगुम्हतेभ्यश्च वो नमो नमो. गृह्येभ्यो गृह्यपतिभ्यश्च वो नमो नमो. व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो. गणेभ्यो गणपतिभ्यश्च वो नमो नमो. विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो. महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो. रथेभ्यो रथेभ्यश्च वो नमो नमो. रथेभ्यो रथपतिभ्यश्च वो नमो नमः. सेनाभ्यः सेनानिभ्यश्च वो नमो नमः. छन्द्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमः. तच्छद्भ्यो रथकारेभ्यश्च वो नमो नमः. कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः. पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः. सुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो. मृगयेभ्यः शनिभ्यश्च वो नमो नमः. शभ्यः स्वपतिभ्यश्च वो नमः.
नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय शतधन्वने च नमो गिरिशाय च शिविष्टाय च नमो मीढुष्टमाय च सुमते च नमो हर्षाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्र्याय च सेभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमः मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वराय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिसर्वाय च नमः आशषेणाय च सुरथाय च नमः शूराय च वविन्दते च नमो वर्मिणे च वरोधिने च नमो विल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्टवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च सुधमते च नमः तीक्ष्णे च वे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च भट्याय च नमो वर्षाय च वर्ष्याय च नमो मेद्याय च विद्युत्याय च नमः इद्र्याय च तप्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्द्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः पतरणाय च उत्तरणाय च नमः आतार्याय च लाद्याय च नमः शष्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षणयाय च नमः कवर्दिने च पुलस्तये च नमो गोष्ठ्याय च गिह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमः लोप्याय च ललप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्णाय च पर्णसद्याय च नमः पगुर्माणाय च विघ्नते च नमः आखितते च प्रखितते च नमः वारिकेभ्यो देवानाग्मदयेभ्यो नमः विक्षीणकेभ्यो नमः विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमेवत्केभ्यः द्रापे अन्धसस्पदे दरिद्रन्नीललोहिता येषां पुरुषाणाम् येषां पशूनां मा भेर्मा रोमा येषां किञ्चनाममत या ते रुद्रशिवा तनो शिवा विश्वाह भेषजे शिवा रुद्रस्य भेषजे तया नो मृडजीवसे इमागुं रुद्राय तपसे कवर्धिने क्षयद्वीराय प्रभरामहे मतिम् यथा नश्यमसद्युपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनो मयस्कृतिक्षयद्वीराय नमसा विधेमते यच्छं च योश्च मनुराजे पिता तदस्याम तव रुद्र प्रणीतव मानो महान्तमुतमानो अर्भकं मानो क्षन्तमुतमानो क्षितम् मानो वधे पितरं मोदरादरं प्रियामानस्तनभो रुद्ररीरिषः मानस्तो केतनये मान आयुषि मानो गोषमानो अश्वे सुरीरिषः वीरान्मानो रुद्रभामितो वधिर्हविष्मन्तो नमसा विधेमते आरार्ते गोघ्नौ दोरसग्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अतिदेव ब्रूयधा च न शर्मयच्छद्वराः स्वहेश्रुतं गर्तसदं युवानं मृगन्न भीममुपहग्रमुग्रम् मृडाचरिद्रे रुद्रस्तवानो अन्यन्ते अस्मिन्नवपन्तु सेनाः परिणो रुद्रस्य हेतुर्विणक्तिपरित्येषसि दुर्मतिरघायोः अवस्थिरामघवध्यस्तमेढमेध्वस्तोकायतनयाय मृडया मेढुस्तमशिवतमः शिवो नः सुमना भव परमे वृक्षायुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विकरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयो न्यस्मन्निवपन्तु ताः सहस्राणि सहस्रदा बाहोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्याम् तेषागुं सहस्रयोजने वधन्मानि तन्मसि
अस्मिन् महत्कर्णवे अन्तरिक्षे भवा अधि नीलग्रीवाश्रितिगण्डा सर्वा अधाक्षमाचराः नीलग्रीवाश्रितिगण्डादिवग्गुं रुद्रा उपस्थिताः ये वृक्षेषु सस्मिञ्जराय नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कवर्दिनः ये अन्येषु विबध्यन्ति पात्रेषु विबतो जलानां ये पथां पत्रयक्षे लभृदायुविदः ये तीर्थानि प्रचरन्ति सुगावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसस्य दिशो रुद्राभिषस्तिरे तेषां सहस्रयोजने वधन्वानि तन्मसि नमः रुद्रेभ्यो ये पृथिव्या येऽन्तरिक्षे दिवि ये सामन्नं मातो वरस्मि स्वस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते न मडयन्तु ते यं तस्मो यश्च नो द्वेष्टितं भोजं भेदधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्ट्यवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु तमश्चयस्सु सुसुधन्वा यो विश्वस्य क्षेत्रदेशस्य यक्षामहेशो मनसाय रुद्रं नमो आविर्देव सर्वन्दवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो यगुं शिवाभिर्मत्सनः एते सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्तवे स्वाहा मृत्तवे स्वाहा ओणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो ॐ अग्नाविष्णुः सजोषसे मा वर्धन्तु वां गिरः झुम्रैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसतिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च मे आधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे ओजश्च मे सहश्च मे आयुश्च मे जरा च मे आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्येष्ठं च मे आधिपत्यं च मे मन्यश्च मे भामश्च मे मश्च मे वंश मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे तुषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपदं च मे रिद्धं च मे रिद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे गात्रं च मे सोश्च मे प्रसोश्च मे क्षीरं च मे लयश्च मे ऋतं च मे ऋतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्तं च मे नमित्रं च मे भयं च मे सुगं च मे शयनं च मे शूषा च मे सुदिनं च मे ऊर्जा च मे सुनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपेतिश्च मे कृष्टिश्च मे वृष्टिश्च मे जैत्रं च मे ओदद्वं च मे रयश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे नञ्च मे शुश्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे डवश्च मे श्यामाकाश्च मे नीवारा आश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीशं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च मे आपश्च मे वीरोधश्च मे ओषधयश्च मे कृष्णवच्चं च मे कृष्णवच्चं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे एमश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे अश्नौ च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे मूर्धा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे
अग्गुं षष्टमे रश्मिष्टमे दाभ्यष्टमे धिपतिष्टमे उपागुंसष्टमे अन्तर्यामष्टमे इन्द्रवायवष्टमे मैत्रावरुणष्टमे आश्विनष्टमे प्रतिपस्थानष्टमे शुक्रष्टमे मन्देचम आग्नेष्टमे वैश्वदेवष्टमे ध्रुवष्टमे वैश्वानरष्टमे ऋतुग्रहाष्टमे इन्द्राग्नष्टमे वैश्वदेवष्टमे मरुत्ततीयाष्टमे माहेन्द्रष्टमे आदित्यष्टमे सावित्रष्टमे सारस्वतष्टमे पौष्णष्टमे पात्नीवतष्टमे हार्योजनष्टमे ऋद्मश्चमे वरहिश्चमे वेदिश्चमे दृष्ण्याश्चमे सुतश्चमे तमसाश्चमे ग्रामाणश्चमे सुरवश्चमे परवाश्चमे धिसवणे चमे द्रोणकलशश्चमे वायव्यानि चमे भूतविश्चमे आधमनीयश्चमे आग्नेयर्धं चमे हवृद्धानं चमे गृहाश्चमे सदश्चमे पुरोडाशाश्चमे पचदाश्चमे विवृतश्चमे सुगागारश्चमे अग्निश्चमे धर्मश्चमे अर्कश्चमे सूर्यश्चमे प्राणश्चमे समेधश्चमे पृथ्वीश्चमे दितिश्चमे द्यौश्चमे शक्कुरीरङ्गुलयो दिशश्चमे यज्ञेन कल्पतां वृक्षमे सामचमे स्तोमचमे यजश्चमे दीक्षाचमे तपश्चमे ऋतुश्चमे वृतञ्चमे होरात्र्यो वृष्ट्या बृहन्तरे चमे यज्ञेन कल्पेताम् गर्भाश्चमे वत्साश्चमे त्रिविश्चमे त्रिवीचमे द्वितीयवाच्चमे द्वितीयोहीचमे पञ्चावीचमे त्रिवत्सश्चमे त्रिवत्साचमे तूर्यवाच्चमे तुर्योहीचमे षष्ठवाच्चमे षष्ठौहीचमे उक्षाचमे वसाचमे ऋषभश्चमे वेहच्चमे नड्वाचमे धेनुश्चमे आयुर्यज्ञेन कल्पतां प्राणयज्ञेन कल्पतां पानयज्ञेन कल्पतां ज्ञानयज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां पुंसोत्रयज्ञेन कल्पतां मनोयज्ञेन कल्पतां वाग्यज्ञेन कल्पतां आत्मायज्ञेन कल्पतां यज्ञोयज्ञेन कल्पताम् एकाचमे त्रिश्चमे पञ्चचमे सप्तचमे नवचम एकादशचमे त्रयोदशचमे पञ्चदशचमे सप्तदशचमे नवदशचमे एकविंशतिश्चमे त्रयोविंशतिश्चमे पञ्चविंशतिश्चमे सप्तविंशतिश्चमे नवविंशतिश्चमे एकत्रिंशच्चमे त्रयस्त्रिंशच्चमे चतुष्टमे अष्टौचमे द्वादशमे षोडशचमे विंशतिश्चमे चतुर्विंशतिश्चमे अष्टाविंशतिश्चमे द्वात्रिंशच्चमे षट्त्रिंशच्चमे चत्वारिंशच्चमे चतुश्चत्वारिंशच्चमे अष्टाचत्वारिंशच्चमे वाजश्च प्रसवश्च पिशश्च कृतश्च सुवश्च मूर्धा च व्यान्ति व्यश्न्यश्चान्त्यायनश्च भुवनश्च भुवनश्चाधिपतिश्च ॐ ईडादे मुहुर्मनुर्यज्ञने बृहस्पतिरुक्थावदानि सगुंस सद्विश्वे देवासोक्तवाच पृथिवी मातर्मामाहिगुं सेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुवतीं देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु सौभाग्ये पितरो न वदन्तु ओम शांति शांति शांतिः पतये हर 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 महादेव।